नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। सा मे वाग्देवता निवसतु वदने सर्वदा सुप्रसन्ना। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अजामेकां लोहितशुक्लकृष्णां बहुवी प्रजा सृजमानां नमामः। अजायेतां जुषमाणां भजन्ते जहत्येनां भुक्तभोगान् नमस्तान्। कपिलाय नमस्तस्मै येनाविद्यो दधौ जगतिमग्ने कारुण्यात् सांख्यमयी नौरिव विहिता प्रतरणाय। सनकश्च सनन्दश्च तृतीयश्च सनातनः कपिलश्चासुरिश्चैव वोढुः पञ्चशिखस्तथा सप्तैते ब्रह्मणपुत्राः सप्त प्रोक्ता महर्षयः। कपिलाय महामुनये मुनये शिष्याय तस्य चासुरये पंचशिखाय तथेश्वर कृष्णाय ते नमस्यामः। ओम नमः कपिलादिभ्यः सांख्य संप्रदाय कर्तृभ्य ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। गतदिने सांख्य कारिकायाः प्रायः अन्तिम भागं वयम् आगताः एव स्मः। समाप्तप्रायः ग्रन्थः। तत्वाभ्यासात् कीदृशं ज्ञानम् उत्पद्यते नास्मिनाहं न मे इत्याकारकम्। तत्र आत्मनः अप्रसवधर्मित्वम् अकर्तृत्वम् अस्वामित्वञ्च तस्य ज्ञानस्य विषयः एवं अस्माभिरुच्यते चेदपि वस्तुतः तत्र अविषयकमेव ज्ञानम् उत्पद्यते। यतः तत्र द्रष्टा दृश्य दर्शनम् इति विभागः नास्ति। अतः यादृशं ज्ञानम् उत्पद्यते तज्ज्ञानं तावत् किमाकारकमिति वक्तुं न शक्यते। यतः ज्ञानस्य आकारप्रतिपादनाय घटमहं जानामि इत्याकारकं ज्ञानम् इत्युच्यते। तत्र ज्ञानस्य आकारप्रतिपादनाय विषय विषयी विभाजनं तु आवश्यकमस्ति। किन्तु एतद्यद् ज्ञानं जायते तज्ज्ञानं पुनः विषय विषयी विभागः विशेषः तत्र नास्ति। त्रिपुटीलयः इत्येव उच्यते। अतः इदं यद् ज्ञानमस्ति तद् वृत्तिरूपं ज्ञानं नास्ति। प्रमाणम् इति वृत्तिः, किन्तु अत्र वृत्तिरूपमिदं ज्ञानं नास्ति। एतद् व्यक्ताव्यक्तज्ञ विज्ञानम् इत्येव उच्यते। विज्ञानं नाम विषयस्य उपलब्धिमात्रं, तस्य पुनः इदमाकारकं ज्ञानम् इति प्रतिपादनमपि अशक्यम्। अथापि जिज्ञासूनां शास्त्रे प्रवृत्त्यर्थं साधने प्रवृत्त्यर्थं अरुन्धति वसिष्ठ न्यायेन इदमुच्यते। तादृशं किंचित् ज्ञानं जायते। वस्तुतः तस्य ज्ञानस्य आकार प्रख्यापनमपि न शक्यम्।
एवञ्च इतादृशं यद् ज्ञानं जायते तज्ज्ञानं तेन ज्ञानेन किं सिद्ध्यति इति तत्र उक्तं निवृत्तप्रसवाम् अर्थवशात् सप्तरूप विनिवृत्तां प्रकृतिं प्रेक्षकवदवस्थितः पुरुषः पश्यति स्वस्थः इति फलमुक्तम्। यदा ईदृशं ज्ञानं जायते तत्त्वाभ्यासात् तदा प्रकृतिरपि निवृत्तप्रसवा संजायते। भोगम अपवर्गम च न प्रसूते, भोगार्थम शरीरादिकम न प्रसूते, अपवर्गार्थमपि यत् भोगापवर्गयोः कृते सृष्टिरपेक्षते महदादिक्रमेण प्रत्यय सर्गादिकमपि अपेक्षितमस्ति। प्रत्यय सर्गे बुद्धेः धर्मेषु यद् ज्ञानमिति यद् धर्मः यः धर्मः अस्ति तदेव मोक्षस्य कारणम् उपायः तत्सर्वं नापेक्षितं भवति। अतः प्रकृतिः निवृत्तप्रसवापि भवति, अर्थवशात् सप्तरूप विनिवृत्ता अपि भवति। सप्त ये भावाः बध्नन्ति पुरुषम् अथवा यैः सप्तभिः भावैः प्रकृतिः आत्मना आत्मानं बध्नाति तदनपेक्षितमस्ति इति कृत्वा पुरुषः प्रेक्षकवद् अवस्थितः स्वस्थः तां प्रकृतिं पश्यन् भवति। कियत्पर्यन्तं यावत्पर्यन्तं शरीरमस्ति सः प्रेक्षकवदेव पश्यति, उदासीनः। स्वस्थः इति उच्यते। स्वस्थः इत्युक्ते रजस्तमो वृत्ति रजस्तमो रूप कलुषेण असंभिन्न सन् प्रकृतिं पश्यति। यदा अविवेकः अस्ति तदा सत्व पुरुषयोः मिश्रणं भवति। इत्युक्ते तयोः परस्पर वैलक्षण्यं भेदः अधिगतो न भवति। अतः सत्वस्य लिंगस्य यत् क्रियादिकं दुःखादिकं तत्सर्वं पुरुषे आरोप्यते। अतः पुरुषोऽपि सक्रियः इव भाति, अवभासते। यदा तु तत्व व्यक्ताव्यक्तज्ञ विज्ञानम् उत्पद्यते ततः परं रजस्तमो वृत्ति कलुषं बुद्धिं न स्पृशति। रजोगुणः तमोगुणः वा बुद्धिं स्प्रष्टुं न शक्नोति। तत्र कलुषमिति उच्यते। यतः रजकारणेन तमकारणेन च दुःखमोहाभ्यां पुरुषः संदिग्धो भवति, संभिन्नो भवति। किंतु सात्विकी बुद्धिः तदा तिष्ठति। सात्विकी बुद्धिः अस्ति इति कारणेन एव तस्य तथा शरीरादि धारणमपि तदा अस्ति। एवं सात्विक्या बुद्ध्या एव यदा सा प्रकृतिं सः पुरुषः प्रकृतिं पश्यति तस्मिन् समये एव तस्य उपदेशादिदान शक्तिः नाम स एव जीवन्मुक्तः इति उच्यते। स एव ब्रह्मवित् पुरुषः। तस्यैव वाक्यं उपदेशरूपं भविष्यति। तस्यां दशायां स्थितः एव यथा उक्तं पूर्वं भगवान् कपिलः निर्माणचित्तमधिष्ठाय आसुरये तन्त्रं प्रोवाच इति। तत्र निर्माणचित्तमधिष्ठाय
यः योग्यः पुरुषः तस्य कृते उपदेशादिकं तस्मिन् काले दीयते। अतएव शास्त्रस्यापि प्रामाण्यम्, अन्यथा शास्त्रस्यापि प्रामाण्यं न स्यात्। किन्तु तदा अपि अयं प्रश्नः उपतिष्ठते यत् संयोग प्रकृति पुरुषयोः पंगबन्धवत् संयोगादेव सृष्टिः संभवति। पंगबन्धवदुभयोरपि संयोगस्तत्कृतः सर्गः इति पूर्वं कारिकायाम् उक्तमस्ति। तर्हि सम्प्रति अपि तत्त्वज्ञानोत्तरमपि सात्विक्या बुद्ध्या प्रेक्षकवद् अवस्थितः स्वस्थः पुरुषः ताम प्रकृतिं पश्यति इत्युक्ते प्रकृत्या सह संयोगस्तु तदानीमपि वर्तते। एवञ्च संयोगस्य सत्त्वे कथं तत्कृतः सर्गः न जायते, तत्कृता सृष्टिः न जायते इति प्रश्नः उपतिष्ठते। यतः प्रतिबंधकाभावे कार्ये कारणे सति कार्यं तु उत्पद्यते कारण व्यापारे। अत्र कारणं संयोगः, कार्यं सृष्टिः। अपि च अत्र या प्रकृतिर्वर्तते तस्याः प्रकृतेः स्वरूपं किम्? प्रकृतेः स्वरूपम् उक्तम् अचेतनं जडं विषयः इति उक्तम्। एवञ्च भोग विषयता तो प्रकृतेः तदानीमपि अस्ति, जड़ता तदानीमपि अस्ति, अचेतनता तदानीमपि अस्ति। तादृशी प्रकृतिः संयोग प्रकृति पुरुष संयोगे सत्यपि कुतः न परिणमते। अपवर्गो जातः इति कारणेन न परिणमते इति उच्यते वा इति उच्यते चेदपि क्लेशः। यतः अपवर्गः पुरुषस्य प्रयोजनं, पुरुषस्य अर्थः। तत् संपन्नं चेत् पुनः किमर्थं सृजति इति प्रश्न क्रियते वा? तथा न प्रष्टव्यं। यतः इदानीं सकृद् भुक्तमपि पुनर्भोजनाय वयं प्रवर्तामहे। पुनर्भोजनाय प्रकृतिरपि अस्माकं शरीरादिकं धारयति वा न वा? धारयति एव। सकृद् कश्चित् शब्दः श्रुतः, पुनरपि तच्छब्दश्रवणाय सृष्टिः अग्रे अनुवर्तते एव। सकृद् कश्चित् गन्ध प्राप्तः, तद्गन्धप्राप्तये पुनः सृष्टिः अग्रे सरति। तद्वदेव इदानीं व्यक्ताव्यक्तज्ञ विज्ञानं जातं चेत् पुनः तदेव ज्ञानं प्राप्तुं पुनः सृष्टिर्भवतु, पुनः अपवर्गार्थं पुरुषः यतेत। अतः तत्र उक्तं दृष्टा मया इत्युपेक्षक एको द्रष्टाहमित्युपरमति अन्या सति संयोगे पितयोः प्रयोजनं नास्ति सर्गस्य इति षट्षष्ठी कारिका उक्ता। एषा प्रकृतिः मया दृष्टा इति उपेक्षया एव तां पुनः भोक्तुं नेच्छति। अहमनया दृष्टा अस्मि इति प्रकृतिरपि उपरमति। अतः प्रयोजनाभावादेव सृष्टिः न संजायते। किमर्थम् एवम् उच्यते इत्युक्ते यावत्पर्यन्तं विवेकख्यातिः न संभवति तावत्पर्यन्तं शब्दादि उपभोगोपि संभवति। यतः उपभोगः अविवेकख्याति निबन्धनः, अविवेकख्यातिजन्यः एव सर्वविध उपभोगः। इदानीं पूर्वं किमुक्तं? प्रतिबन्धकाभावे कारणसत्त्वे कार्योत्पत्तिः।
इदानीं तु कार्य कारणमेव नास्ति, कारणं तु अविवेकख्यातिः, विवेकख्यात्या अविवेकख्यातिः नष्टा इति कृत्वा कारणाभावादेव कार्याभावः। यतः बीजं नास्ति चेत् अंकुरोत्पत्तिर्न भवति, तद्वत् अविवेकख्यातिरूप बीजस्य अभावात् सृष्टिरूपा अंकुरः न संजायते। अतः इतः पूर्वं यः पूर्वपक्ष उपस्थापितः, यथा सकृत् उपभुक्तः शब्दादः शब्दादिरपि पुनरुप सकृत् उपभुक्तं शब्दादिमपि पुनरुपभोक्तुं सृष्टिः संचरति, तद्वदेव सकृत् तत्त्वज्ञाने जाते पुनः एतादृशं ज्ञानं मम अस्तु इत्येतदर्थं पुनः सृष्टिः कुतः न जायते इत्युक्ते यदा विवेकख्यातिरुत्पद्यते ततः परं शब्दादीनां विषयाणाम् उपभोगाय पुरुषः न प्रवर्तते। विवेकख्यातिमपि सकृत् प्राप्तः अहं प्रकृत्यादिभ्यो भिन्नः इति विज्ञानं प्राप्य पुनः तादृश विज्ञान प्राप्तये तस्य उत्साहः न भवति। किमर्थं न भवति इत्युक्ते शब्दादि विषयोपभोगस्य पौनःपुण्य अथवा सत्यं पौनःपुण्यमिव अस्य ज्ञानस्य प्राप्तौ पौनःपुण्यं पुरुषस्य न इष्टं। कुतः इत्युक्ते यावत्पर्यन्तं पुरुषस्य अविवेकख्यातिरस्ति तावत्पर्यन्तमेव शब्दादीनां पुनः पुनः भोगाय तस्य यत्नः। यदा विवेकख्यातिरुत्पन्ना तदा पुनः प्राकृतं सर्वं मया भोक्तव्यम् इत्येव नास्ति। अतः यं या विवेकख्यातिः, यमपि विवेकख्यातिः वस्तुतस्तु प्रकृतिरेव। पुरुषस्य तु ज्ञाने कदापि न्यूनता एव नासीत् यत् पुरुषः नवीनतया जानीयात्। अतः तत् प्राकृतं शब्दादिकं यथा सः उपेक्षते तद्वदेव प्राकृतिं विवेकख्यातिमपि वस्तुतः उपेक्षते। अतः मम अपवर्गाय पुनरपि अहम् एतादृशं ज्ञानं प्राप्नोमि इत्यादि विचाराणां सम्भव एव नास्ति। अतः पुरुषस्य विमोक्षणार्थं भोगः अपवर्गश्च प्रकृतेः सृष्ट्यारंभे प्रयोजनं तदुभयमपि सम्प्रति नास्ति। पुरुषस्य प्रयोजनमेव नास्ति। पुरुषः न विमोक्षं न वा भोगं तदा समीहते। प्रयोजनाभावादेव सृष्टिः न संभवति। एवमुक्तं चेत् पुनः अपि तत्र प्रश्नः आगतः, तर्हि यदा एवं विवेकख्यातिरुत्पन्ना ततः परमपि सात्विक्या बुद्ध्या प्रकृत्या सह संयुक्तः एव पुरुषः प्रकृतिं निवृत्तप्रसवाम् अर्थवशात् सप्तरूप विनिवृत्तां पश्यति। तत्कथम्? यतः प्रयोजनं संपन्नं तर्हि शरीरमपि नश्येत्, तत्क्षणमेव तस्य प्रकृति संबंधोपि नष्ट स्यात्, तथा तु न दृश्यते। अयं तु उपेक्षकः इव पुरुषेण प्रकृत्या संभिन्नः एव तिष्ठति। अस्तु नाम सात्विकीं बुद्धिमाश्रित्य इत्यनेन इदं प्रमाणितं भवति यत्
तर्हि एवम् उच्यते तत्र तस्य प्रारब्ध कर्म फलम् अस्ति इति कृत्वा तस्य तावत् शरीरस्थितिः तस्य अयम् अर्थः यत् मुक्तिः न सम्भवति एव यतः कर्माणि तु कर्माशयः अनियत विपाककालः भवति कियता कालेन कर्मणां विपाकः भवति आशयानां विपाकः भवति भोगः संभवति इत्यत्र तु नियमः कोऽपि नास्ति अनियत विपाककालः अनियत विपाककालानां कर्माशयानां क्षयाभावात् इदानीं विवेकख्यातिरुत्पन्ना चेदपि यथा आरब्ध प्रारब्ध कर्म वशात् इदं शरीरं तिष्ठति तर्हि अनियत विपाक कालानां कर्माशयानामपि भोगार्थं पुनः शरीरं सृज्येत तच्छरीरस्य पुनरपि तथैव इत्युक्ते मोक्षस्य संभावना एव नास्ति अतः तत्र उक्तं सम्यक् ज्ञानाधिगमात् धर्मादीनाम् अकारण प्राप्तौ तिष्ठति संस्कारवशात् चक्रब्धमिवत् धृतशरीरः एतदपि गतदिने आलोचितमेव आसीत् अथापि दर्शयामः यथा कुलालः घटनिर्माणार्थं चक्रं भ्रामयति चक्रं भ्रमत् भवति किञ्चित् कालं घटनिर्माण समाप्ते परमपि संस्कारवशात् तद्वदेव यस्य कर्मणः फलं प्रारब्धमस्ति कर्म एकं तु भवति संचितम् एकं भवति प्रारब्धम् यत् संचितं तस्य एतावता विपाकः न सञ्जातः तस्य विपाकः अग्रे भविष्यति प्रारब्धम् इत्युक्ते यस्य फलादिकं सम्प्रति भुज्यमानमस्ति यत् प्रारब्धं तस्य तत्क्षणात् क्षयः न भवति तत्तु भुक्त्वा एव समापनीयम् यतः भोगः एकवारम् आरब्धः अस्ति तस्य पूर्णतया भोगः समापनीयः यथा चक्रस्य भ्रमणम् आरब्धं यावत्पर्यन्तं चक्रस्य संस्कारः अस्ति तावत्पर्यन्तं भ्रमति तद्वदेव यावत्पर्यन्तम् अयम् इदं प्रारब्धमस्ति तावत्पर्यन्तं शरीरमपि तिष्ठति किन्तु अग्रे यस्य प्रारंभो न जातः अविपक्वः कर्माशयः तस्य पुनः प्रारब्धत्वं नास्ति तत् पुनः भोगार्थं शरीरादिकं न सृजति कुतः धर्मादीनाम् अकारण प्राप्तौ धर्मः अधर्मः पाप पुण्यादीनां तदा कारणत्वमेव नश्यति यथा कश्चित् किञ्चित् बीजं यावत्पर्यन्तं तस्य बीजस्य अंकुरोत्पत्ति सामर्थ्यम् अस्ति तच्च बीजं सिक्तायां भूमौ स्थाप्यते तदा एव तस्मात् बीजात् अंकुरोत्पत्तिः अत्र तु किं भवति एकं भवति धर्मादयः ये संसार कारणानि धर्मः अधर्मः पाप पुण्यादिकं तत् सर्वं दग्धबीजवत् भवति तेषां कारणत्वं नश्यति अकारणत्वं प्राप्तं भवति दग्धबीजात् अंकुरप्रसवः भवति वा न भवति अपि च बीजस्यापि धर्मादीनां बीजस्यापि सिक्त भूमौ एव अंकुरोत्पत्तिः संभवति तथैव धर्मादीनामपि क्लेशरूप सलिलेन सिक्तायां बुद्धिभूमौ एव संसार सृष्टि सामर्थ्यम् अतएव धर्मादयः
प्रलय काले अपि तिष्ठन्ति किन्तु तदा सृष्टिः नास्ति। कुतः? यतः बुद्धिरूपा भूमिः तदा नास्ति, सर्वं प्रकृतौ अव्यक्तं तिष्ठति। बुद्धिरूपा सा भूमिः यदा क्लेशसलिलेन सिक्ता भवति तदा एव तत्र धर्मादीनां संसार जनन सामर्थ्यम्। अत्र तु एकं धर्मादीनामपि दग्धबीजभावो भवति, बुद्धेरपि तत्वज्ञान रूप ज्ञान सूर्येण, तत्वज्ञान रूपेण सूर्येण बुद्धेः क्लेश रूपं शलिलं यदस्ति तन्निपीतं भवति। अतः बुद्धिभूमिरपि ऊषरा जायते, अतः पुनः सृष्टिः न संभवति। तदा यथा संस्कारवशात् चक्रं किंचित् कालं भ्रमति तथैव इदं शरीरमपि प्रारब्धवशात् उत्पन्नं। यावत् प्रारब्धमस्ति तावत् कियत् कालं तत् चक्रं भ्रमति यावत् पर्यन्तं संस्कारः अस्ति, एवं कियत् कालं एतत् शरीरं तिष्ठति यावत् पर्यन्तं प्रारब्धं न समाप्तं। तस्य च प्रारब्धस्य कदा नाशः? नाशः नास्ति, तत् भोगेन एव समापनीयम्। तत्र नाभुक्तं क्षीयते कर्म इत्यादि अपि अस्ति, अपि च छान्दोग्य श्रुतिरपि अस्ति। ब्रह्मसूत्रमपि अस्ति, भोगेन त्वितरे क्षपयित्वाथ संपत्स्यते इति ब्रह्मसूत्रम्। तस्य अयमर्थो भवति तस्य सूत्रस्य, भोगेन तु इतरे, इतर शब्दस्य तत्र द्वितीया द्विवचनं कर्मणि प्रयोगः। इतरे इत्युक्ते पुण्यपापे। इदानीम् उक्तं खलु द्विधा भवति, एकम् आरब्धम् अन्यदेकं सञ्चितम्। संचिताद् इतरं यदस्ति आरब्धं, तादृशम् आरब्धं पुण्यपापं भोगेन क्षपयित्वा अथ संपद्यते, मुक्तः संपद्यते, ब्रह्म रूपताम् आपनोति। यत्तु अनारब्धं पुण्यपापं, यस्य प्रारंभः न जातः, अनारब्ध पुण्यपापादीनां तु तत्त्वज्ञानेनैव नाशो भवति। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा इति गीतायामपि भगवता उक्तं। तत्रापि इदमेव तात्पर्यम्, ज्ञानरूपेण अग्निना कर्म भस्मसात् भवति। किं कर्म इत्युक्ते अनारब्धं कर्म भस्मसात् भवति। यद् आरब्धं तस्य भोगस्तु कर्तव्यः। अपि च छान्दोग्येऽपि उच्यते, तस्य तावदेव चिरं यावन्न विमोक्ष्ये। तस्य जीवन्मुक्तस्य पुरुषस्य अधिगत तत्त्वज्ञानस्य तावदेव शरीरं तिष्ठति। चिरमिति उक्तम् इत्युक्ते प्रकृति प्राकृत संबंधः तावदेव तिष्ठति, अथवा तावानेव चिर शब्दस्य विलम्बः अर्थः, तावानेव तस्य विलम्बः। यावन्न विमोक्ष्ये इत्युक्ते यावत् प्रारब्ध फलं निःशेषम् उपभुक्तं न भवति। अस्मिन् विषये वेदान्तादि ग्रन्थेषु विस्तरेण चर्चा अस्ति। जीवन्मुक्तः, विदेहमुक्तः, कियत् पर्यन्तं शरीरं तिष्ठति इत्यादि।
एतेन इदानीं यः पूर्वपक्षः आसीत् कियत्पर्यन्तं शरीरं तत्र मोक्षः भवति वा न वा इत्येव संशयितम् आसीत्। मोक्षः भवत्येव यावत्पर्यन्तं प्रारब्धं यत् शरीरम् उत्पन्नं तस्य शरीरस्य यत् प्रारब्धमस्ति तद् यावत् तिष्ठति। इदानीं तत् कियत् कालं तिष्ठेत्? इदानीं पुनः जन्म प्राप्तिः न संभवेत् खलु इति संशयस्वस्त्येव। प्रारब्धं यदस्ति तत्तु अस्माभिः आकलयितुं न शक्यते। अतः मम तादृशं किञ्चित् प्रारब्धमस्ति, विपक्वमेव फलमस्ति, यस्य भोगाय पुनरेकं शरीरं धर्तव्यं स्यात् इति तथा किमपि अस्ति वा? अतः तत्र द्वितीय अनन्तरकारिकायाम् उच्यते कदा वस्तुतः देह शरीरपातः भवति, कदा मुक्तिः भवति, तत्र उच्यते प्राप्ते शरीर भेदे चरितार्थत्वात् प्रधान विनिवृत्तौ ऐकान्तिकम् आत्यन्तिकम् उभयं कैवल्यमाप्नोति। कियत्पर्यन्तं स्थातव्यम् इत्युक्ते यावत्पर्यन्तम् इदं शरीरमस्ति, यतः इदं यत् शरीरमस्ति तत्र ये भोगाः अवशिष्यन्ते ते एव प्रारब्धाः। नवीन शरीरस्य कृते प्रारब्धं कारणं नास्ति। नवीन शरीरस्य कृते तु इदानीं यत् सञ्चितमस्ति एतत् शरीरपातात् परं तस्य विपाको भविष्यति, तेन नवीन शरीरस्य उत्पत्तिः। अतः सम्प्रति यत् शरीरमस्ति तच्छरीरे भोज्यमानं फलमेव प्रारब्धजन्यम्। अतः प्राप्ते शरीर भेदे इति उच्यते। शरीर भेदः इत्युक्ते शरीरस्य नाशः। भेदः अत्र नाशः। शरीरं यदा भिन्नं नष्टम्, अतः शरीर भेदे प्राप्ते चरितार्थत्वात् प्रधान विनिवृत्तौ प्रकृतेः यः भोगापवर्गरूपः पुरुषार्थः प्रयोजनं तस्य प्रयोजनस्य चरितार्थत्वात् प्रधानस्य विनिवृत्तौ। एत विनिवृत्ति शब्दः पूर्वं वियुक्तमासीत् आविनिवृत्तेः लिङ्गस्य इत्यादि। प्रधानमपि पुरुषात् दूरमपसरति तदा ऐकान्तिकम् आत्यन्तिकमिति उभयविधं कैवल्यं प्राप्नोति। येषां कर्माशयानां विपाकः न आरब्धः तेषां कर्माशयानां तत्त्वज्ञानरूपेण अग्निना दाहः संभवति। अतः दग्धबीजभावः भवति तेषां, दग्धबीजमिव तद्भवति। प्रारब्ध विपाकानां येषां तवत् विपाकः प्रारब्धः अस्ति तेषाम् उपभोगेन क्षयो भवति। एतेन सर्वविध कर्मणः भोगस्य निदानभूतं यत् यादृशमपि कर्म वर्तते तस्य सर्वस्य अपि नाशेन पुरुषः ऐकान्तिकम् आत्यन्तिकं च कैवल्यम्। कैवल्यम् इत्युक्ते दुःखत्रयात् विनिवृत्तिः। तादृशं कैवल्यम् अधिगच्छति। एतावता अस्य ग्रन्थस्य प्रतिपादनं यदस्ति तत् समाप्तम्। इदमेव वस्तुतः अस्य ग्रन्थस्य तत्त्वज्ञानालोचनं यत् करणीयं, यत्तु आरम्भे प्रतिज्ञातमासीत् दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतौ। एवञ्च अपघातको हेतुरपि उक्तः तत्त्वाभ्यासात्
नाहम न मे नास्मि नाहम न मे इत्याकारकं यज्ञानं तदेव दुःखापघातस्य हेतुः दुःखापघातश्च कथम् इति तत्रापि उक्तं यत्तु प्रारब्धं तस्य भोगेन क्षयः तच्च प्रारब्धं कियत् कालं तिष्ठति यावत्पर्यन्तं शरीरस्य नाशो नास्ति तावत्पर्यन्तं तत् प्रारब्धम् अन्यत्तु अप्रारब्धम् अप्रारब्ध विपाकं तस्य तु ज्ञानाग्निना एव दाहः जायते अपि च क्लेशरूप सलिलस्य बुद्धिभूमेः नाशात् पुनः सृष्ट्यादिकं न जायते दुःखमपि न संभवति। कथं संभवति तत् तत्व व्यक्ताव्यक्तज्ञ विज्ञानेन तच्च व्यक्ताव्यक्तज्ञ विज्ञानं कीदृशम् अहं व्यक्ताद् अव्यक्तच्च पुरुषः अव्यक्ताच्च भिन्नः पुरुषः तस्यैव रूपं स्वरूपमुक्तं नास्मि नाहं न मे इति। तच्च व्यक्ताव्यक्तज्ञ विज्ञानं कथं जायते तत्र व्यक्तस्य अव्यक्तस्य पुरुषस्य च स्वरूपम् अभिज्ञाय तत्र श्रवण मनन निदिध्यासनादिभिः दृढीकरणं यदा संभवति तदा एव व्यक्ताव्यक्तज्ञ विज्ञानं जायते। तस्य स्वरूप प्रतिपादन परम षष्टितन्त्रम् अत्र एतावता उक्तमस्ति। षष्टि पदार्थाः उक्ताः। अत्यन्तम् आरम्भे एव प्रकृतिः विकृतिः प्रकृति विकृतिः न प्रकृतिर्न विकृति इत्याकारकम् अत्यंत सामान्यं वर्गीकरणं कृत्वा ततः परं प्रमाणं व्यवस्थाप्य तेन प्रमाणेन प्रकृतेः पुरुषस्य च अस्तित्वं पुरुषस्य बहुत्वं तस्य स्वरूपं प्रकृतेः स्वरूपं तयोर्मध्ये कीदृशः भेदः प्रकृतेः उत्पद्यमानस्य व्यक्ततत्त्वस्य महदादेः कीदृशं स्वरूपं कुत्र सारूप्यं कुत्र वैरूप्यं तत्सर्वं प्रतिपाद्य सृष्टेः क्रमः कः अस्ति तदपि प्रतिपाद्य तस्मिन् क्रमे महदादिक्रमेण या सृष्टिः संजायते तत्र महत अहंकारः मनः इंद्रियाणि तेषां लक्षणानि तेषां असाधारण व्यापाराः तेषां धर्माः विस्तरेण चर्चिताः बुद्धेरध्यवसाय रूपो व्यापारः लक्षणं बुद्धेः धर्माः धर्माधर्म ज्ञानाज्ञान वैराग्य वैराग्य ऐश्वर्यानैश्वर्याणि ततः अग्रे अहंकारात् कथं सृष्टिः संभवति द्विविधः सर्गः सात्विकात् अहंकारात् राजस सम्मिश्रात् सात्विकात् अहंकारात् राजस सम्मिश्रात् मनः ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि सृज्यन्ते तामसः यः अहंकारः भूतादिः अहंकारः तैजस अहंकारः यः वर्तते तेन सम्मिश्रात् तामसाहंकारात् तन्मात्राणि जायन्ते तन्मात्राणि पंच शब्द स्पर्शः रूपं रसः गंधः तेषां तन्मात्राणां पुनः परस्पर सम्मिश्रणेन शब्द प्रधानम आकाशम स्पर्श प्रधानो वायुः रूप प्रधानम प्रधानः अग्निः रस प्रधानम जलम गंध प्रधाना पृथिवी जायते
इति सृष्टिक्रमः उक्तः। ततः परं मनः, मनसः कीदृशं तत्र स्वरूपं, तस्य कः व्यापारः, तस्य इन्द्रियत्वं, कर्मेन्द्रिय ज्ञानेन्द्रिय इति उभयात्मकत्वं प्रतिपाद्य अग्रे ज्ञानेन्द्रियाणां व्यापाराः, कर्मेन्द्रियाणां व्यापाराः, एवञ्च आहत्य यानि करणानि सन्ति, बहिःकरणानि 10, अन्तःकरणानि 3, तेषां 13 करणानां सामान्य व्यापाराः के, प्राणाद्याः वायवः पंच इत्यादि प्रतिपाद्य कथं प्रकृतिः एका एव भिन्नस्य पुरुषस्य अथवा एकस्मादेव प्रकृतेः भिन्न भिन्न रूपेण सृष्टिः कथं जायते, तत्रापि समानस्य जलस्य पादपेन स्वीकृतस्य नाना रूपेण परिणामस्य दृष्टान्तादिकम् उक्त्वा अनन्तरं तत्र प्रत्यय सर्गः उक्तः। तन्नाम बुद्धेः यानि सृष्ट्यानि तत्त्वानि 50 विपर्ययः, अशक्तिः, तुष्टिः, सिद्धिः। तत्र विपर्ययस्य 62 विभागाः, अशक्तेः 28 विभागाः, 9 तुष्टयः, 8 सिद्धयः प्रतिपादिताः। तेषां सिद्धीनामपि पुनः श्रवण मनन निदिध्यासन क्रमेण कथं विभाजनम्, तेन यत् तत्त्वज्ञानं जायते तस्य तत्त्वज्ञानस्य फलरूपं यत् आध्यात्मिक आधिदैविक आदि भौतिक दुःखात् विमुक्तिः तदपि उक्तम्। अतः इदानीम् अस्माभिः अत्र प्रमोदः मुदितं मोदमानः इति एताः सिद्धयः कस्य, जीवन्मुक्तस्य एव। इदानीमेव अस्माभिः प्रतिपादितं खलु, यदा रजस्तमो वृत्तिकलुषया बुद्ध्या असंभिन्नः सात्विक्या बुद्ध्या प्रकृतिं तत्र सप्तरूप विनिवृत्तां निवृत्त प्रसवां पश्यति, तादृशस्य जीवन्मुक्तस्य एव एताः सिद्धयः। यः विधेयः मुक्तः तस्य पुनः सिद्धयः अपि न सन्ति, अतः एताः सिद्धयः अपि प्रत्ययसर्गा एव, बुद्धेः सृष्टिरेव। अतः यः विदेह मुक्तः तस्य तु एताः सिद्धयः इति न चिन्तनीयम्। अयम् एकः विषयः। एवञ्च एतत् सर्वं प्रतिपाद्य ततः परं न, ततः पूर्वं तु भौतिकसर्गः भूतादिक्रमेण या सृष्टिः तदपि विस्तरेण चर्चयित्वा तत्र तामसाद् अहङ्कारात् यत् सृज्यते तन्मात्रं, तस्य तन्मात्रस्य पुनः भूतादिक्रमेण या सृष्टिः तत्रापि सूक्ष्म स्थूल माता पितृज क्रमेण सूक्ष्म माता पितृज प्रभूत इति तत्र उल्लेखः। प्रभूतं नाम महद्भूतं प्रकृष्टं भूतम् इति। एवं रूपेण सर्वविध सृष्टेः प्रत्ययसर्गस्य भूतादिसर्गस्य विस्तरेण चर्चां कृत्वा पुरुषः एतस्मात् सर्वस्मात् व्यतिरिक्तः वर्तते इति पुरुषस्य धर्मादिकं यदुपदिष्टं तेनैव सृष्टं भवति, उपदिष्टमेव भवति, तथा उक्त्वा अनन्तरं प्रकृतेः
प्रवृत्तौ प्रकृतेः प्रवृत्तिः कथं भवति तस्यापि वत्स विवृत्ति निमित्तं क्षीरस्य प्रकृतेः अचेतनत्वादिकमपि संसाध्य ततः परम अत्र तत्वाभ्यासः तत्वाभ्यासस्यापि विषयः अत्र विस्तरेण चर्चितः। सप्तभूमयः तत्र तुरीयावस्था ब्रह्मविद् वरिष्ठः ब्रह्मविद् वरीयान् ब्रह्मविद् वरः ब्रह्मवित् तत्र सप्तभूमीनामपि विस्तरेण चर्चा अस्माभिः अत्र उपस्थापिता, यद्यपि कारिकायां नास्ति। तुष्टीनां विषयेपि एवमेव विस्तरेण कारिकायां नास्ति चेदपि आलोचनं तु कृतमेव, सिद्धीनामपि तथा। एवञ्च तादृश तत्त्वज्ञानेन पुरुषः सर्वविध दुःखात् मुक्तिं लभते, तथापि तस्य प्रारब्ध कर्म प्रारब्ध विपाक कर्म वशात् यत् शरीरम् उत्पन्नं यावत् तत् शरीरमस्ति तावत् पर्यन्तं सात्विक्या एव बुद्ध्या प्रकृतिं निवृत्त प्रसवां तदा तस्य दुःखं नास्ति। शरीरमस्ति चेदपि दुःखं नास्ति, यतः प्रकृतिः तदा निवृत्त प्रसवा। नाम शरीरस्य रोगादिकं भवितुमर्हति तत्तु प्रारब्धवशात्, किन्तु तेन तस्य पुरुषस्य दुःखं नैव उपजायते, तदेव सिद्धिः। एवं यदा शरीरं नष्टं भवति तदा पुनः नवीनतया प्रारब्ध विपाक कर्म नास्ति, इत्युक्ते पुनः कस्यचित् कर्मणः विपाकः न प्रारभ्यते, यतः सर्वं कर्म तदा दग्धबीजवत् तत्त्वज्ञान रूपेण अग्निना दग्धं भवति इति कृत्वा पुनः कर्मणः सामर्थ्यं सृष्टि सामर्थ्यं न भवति। एतत् सर्वम् उक्तम् अपि इदं सर्वम् अस्माभिः स्वयं कपोलकल्पिततया न उच्यते, सर्वमपि ऋषीणां अधिगत तत्त्वज्ञानानामेव उपदेशम् अधिकृत्यैव उच्यते। अतः इदं यत् प्रतिपादितं तत्र श्रद्धायाः पाठकानां श्रद्धा भवेत् इत्येतदर्थम् इताः कारिकाः इदानीं वदति। पुरुषार्थज्ञानमिदं गुह्यं परमर्षिणा समाख्यातम् स्थित्युत्पत्ति प्रलयाश्चिन्त्यन्ते यत्र भूतानाम्। इदं यज्ञानम् अत्र उक्तं पुरुषार्थज्ञानं तत् अत्यन्तं गुह्यं, गुहायाम् अत्यंत सूक्ष्म हृदय कंदरे गुप्तम, ये अत्यंतं स्थूल बुद्धयः तेषाम् अज्ञेयं तत्त्वं तत् परमर्षिणा कपिलेन समाख्यातमासीत्। तदेव निर्माणचित्तम् अधिष्ठाय आसुरये कारुण्याद् आसुरये तन्त्रं प्रोवाच। अत्र भूतानां प्राणिनां स्थिति उत्पत्ति प्रलयाः चिन्त्यन्ते। कथं स्थितीनां भूतानां उत्पत्तिः, कथं तेषां लयः, तेषां कथं ते तिष्ठन्ति। अपि च एतत् भूतानां स्थित्युत्पत्ति प्रलयाः अपि वस्तुतः अन्ततो गत्वा किमर्थं चिन्त्यते, बहुषु शास्त्रेषु उच्यते
भूतानां प्राणिनां सृष्टिः कथं संभवति, तेषां लयः कथं संभवति, कथं तावत् जगत् तिष्ठति इत्यादि बहुषु शास्त्रेषु आलोच्यते। किमर्थम् आलोच्यते? एतद् व्यक्ताव्यक्तज्ञ विज्ञानं प्राप्तुमेव। अत्र तादृशमेव ज्ञानं परमर्षिणा भगवता कपिलेन कारुण्यात् प्रदत्तम्। भवतु नाम यत् भगवता कपिलेन प्रतिपादितं तत्र अस्माकं श्रद्धा भवेदपि, सम्प्रति तु इदं सर्वं भवता एव उच्यते, तत्र अस्माकं कुतः श्रद्धा स्यात्? अतः वदति एतत् पवित्रम् अग्र्यम्, एतद् अत्यन्तं पवित्रं। कुतः इदं पवित्रं? यतः दुःखत्रयात् मोचयति, दुःखत्रयम् अपहन्ति, अतः पवित्रम्। अग्र्यं प्रमुखं। बहुविध पवित्राणि वस्तूनि जगति सन्ति, तन्मध्ये एतत् श्रेष्ठं, नाम पवित्रेषु अपि इदं श्रेष्ठमस्ति। भगवान गीतायां वदति न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। तादृशम् अत्यंत पवित्रम् अनुपमम् अन्येभ्यः सर्वेभ्यः पवित्रेभ्यः श्रेष्ठतमम् इदं ज्ञानं मुनिः कपिलः अनुकंपया आसुरये प्रददौ। आसुरिरपि पंचशिखाय दत्तवान्, तेन बहुधा कृतं तंत्रम्। एतत् आरम्भे अस्माभिः आलोचितम् आसीत्, कथं भगवान् पंचशिखः तंत्रम् उक्तवान् इति। षष्टितन्त्रम् इति ग्रन्थः उच्यते। षष्टितन्त्रम् इत्युक्ते तत्र षष्टि अध्यायात्मकः ग्रन्थः इति केचन वदन्ति। केचन पुनः षष्टि भिन्न भिन्न तंत्राणां वर्णनाय भिन्न भिन्न षष्टि ग्रन्था एव प्रणीताः इत्यपि उच्यते। तद्विषये स्पष्टता नास्ति, यतः अयं ग्रन्थस्तु अस्माभिः न दृष्टः। किन्तु यथा इदानीमेव अस्माभिः सांख्यकारिकायाः अध्ययनावसरे बहुत्र वाचस्पतिमिश्राणां भाष्ये तत्त्वकौमुदी व्याख्यायामपि अस्माभिः बहुत्र दृष्टं, यत्र पंचशिखाचार्याणां नामोल्लेखपुरस्सरं यथा स्म भगवान् पंचशिखः इत्यादिकं वदति। इत्युक्ते प्रायः वाचस्पतिमिश्राणां काले अपि अयं ग्रन्थः आसीत्, अयं ग्रन्थः दृष्ट एव आसीत्, तैः अयं ग्रन्थः दृष्टः आसीत्। ततः पूर्वतनग्रन्थेषु इदानीं गौडपादाचार्याणां यद् भाष्यमस्ति तस्य विषये अपि अस्माभिः पूर्वम् आलोचितं। गौडपादानां भाष्ये अपि कानिचन वचनानि सन्ति यत्र भगवतः पंचशिखस्य नामोल्लेखपुरस्सरम् उद्धरन्ति गौडपादाचार्याः। केवलं सांख्यग्रन्थेषु एव न, योगसूत्रस्य यद् व्यासभाष्यमस्ति तत्रापि पंचशिखाचार्यस्य सूत्रम् असकृत् उद्धृतं व्यासभाष्ये।
अपि च योगसूत्रस्य व्यासभाष्यस्य या वाचस्पतिमिश्र कृता टीका वर्तते तत्त्वविशारदी, तत्रापि बहुषु स्थलेषु पंचशिखाचार्याणां वचनम् उद्धृतमस्ति। तेन इदम् अनुमातुं शक्यते यद् वाचस्पतिमिश्राणां काले अपि अयं ग्रन्थः प्रायः तैः दृष्टः आसीत्। एवम् अन्यत्रापि केषुचित् जैनग्रन्थेषु अपि च अहिर्बुद्ध्यसंहितादिषु कुत्रचित् षष्टितन्त्रस्य उल्लेखः तु दृश्यते। इदानीं कपिलप्रणीतं सांख्यसूत्रमिति केचन वदन्ति, यद्यपि सांख्यप्रवचनसूत्रस्य अथवा सांख्यप्रवचनभाष्यं येषां सूत्राणाम् उपरि कृतमस्ति सांख्यसूत्रमिति यत् प्रसिद्धं, तदपि कपिलप्रणीतमिति उच्यते, किन्तु वस्तुतः तत् कपिलप्रणीतं नास्ति इत्येव विदुषां मतं। केचन वदन्ति प्रायः 6-7 शतकेभ्यः पूर्वमेव इमानि सूत्राणि संगृहीतानि, किन्तु इदं तु स्पष्टं यत् सांख्यकारिकाग्रन्थः सम्प्रति सांख्य सूत्रग्रन्थानाम् अपेक्षया प्राचीनः अस्ति। तस्य प्राचीनता कथम् अनुमातुं शक्यते इत्युक्ते प्रायः पंचम शतके, ख्रीष्टीय पंचम शतके, ख्रीष्टात् परं पंचम शतके परमार्थः इति कश्चित् विद्वदुत्तमः महान् विद्वान् आसीत्। सः अस्य आसाम कारिकाणां चीना भाषायां मांडरीन भाषायाम् अनुवादं कृतवान्। एतत् अस्माभिः आरम्भे आलोचितमपि आसीत्। अतः अवश्यमेव यदि कश्चित् ग्रन्थः तस्मिन् काले अन्य भाषायाम् अनुवाद्यते इत्युक्ते तस्य अवश्यं तस्मिन् काले अत्यन्तं प्रचारः अपि च प्रतिष्ठा स्यात्, अन्यथा तस्य अनुवादः न स्यात्। तर्हि अवश्यमेव न्यूनातिन्यूनं 100 वर्षेभ्यः पूर्वं तु अयं ग्रन्थः रचितः स्यादेव। झटिति तस्य रचना जाता, झटिति एव अन्य भाषायां नाम चीना भाषायां तस्य अनुवादः भवेत् इति तु नास्ति। तत् कियत् पूर्वं गन्तुं शक्नोति एषः सांख्यकारिका ग्रन्थः इत्युक्ते वसुबन्धुः तावत् बौद्धदार्शनिकः। वसुबन्धुः प्रायः 4th शतकस्य आरम्भे आसीत् इति निश्चयः अस्ति। वसुबन्धोः यः ग्रन्थः अस्ति तत्र तदपेक्षया ईश्वरकृष्णः प्राचीनः वर्तते। इत्युक्ते 4th शतकात् पूर्वतनः ग्रन्थः अस्ति अयं सांख्यकारिका ग्रन्थः। तर्हि न्यूनातिन्यूनम् इदानीं प्रायः षोडशशतवर्षेभ्यः पुरातनः अयं ग्रन्थः इति स्वीकर्तुं शक्यते। न्यूनातिन्यूनं 17 शतवर्षेभ्यः पूर्वम् इति प्रायः तथा वक्तुं शक्यते। अस्य याः टीकाः सन्ति सांख्यकारिकायाः ताः टीकाः अपि अत्यन्तं प्राचीनाः। तासां टीकानां
कालनिर्णयः अपि न सुकरः। विशेषतः इदानीं माठरवृत्तेः, गौडपादभाष्यस्य, युक्तिदीपिका ग्रन्थस्य, सांख्यचन्द्रिका इति काचित् टीका अत्यन्तं प्राचीना आसीत् इति उच्यते। स ग्रन्थः प्रायः इदानीं लभ्यते वा न वा इति अन्वेष्टव्यमस्ति। सांख्यकारिकाः कारिकायाः काश्चन टीकाः मया उल्लिखिताः, याः टीकाः मया दृष्टाः सन्ति, नाम दृष्टाः सन्ति नाम ग्रन्थे कुत्रचित् उल्लेखः इति न, वस्तुतः एनां टीकाम् अहं दृष्टवान् अस्मि, पठितवान् अस्मि। तादृश्यः टीकाः एव मया भवतां पुरस्तात् उपस्थापिताः। तदपेक्षया अन्याः बह्व्यः टीकाः सन्ति, तेषाम् उल्लेखः मया आरम्भे नैव कृतः। यथा इदानीमेव सांख्यचन्द्रिका इति टीका, सांख्यकौमुदी, इदानीं सांख्यतत्त्वकौमुदी वाचस्पतिमिश्राणां, सांख्यकौमुदी इति अपरा टीका आसीत्। या टीका केनचित् वङ्गीयेन रामकृष्णभट्टाचार्य नामधेयेन रचिता आसीत्। सा टीकापि मया न दृष्टा, केवलं तस्य नाम एव श्रुतं मया। एवं बहुविधाः टीकाः अस्याः सांख्यकारिका ग्रन्थ अस्य सांख्यकारिका ग्रन्थस्य एव अस्ति। एवञ्च अयं यः पंचशिखा, पंचशिखस्य षष्टितन्त्रम् आरभ्य अयं ग्रन्थ प्राचीनता परम्परादिकं सर्वम् अस्माभिः आलोचितं। तत्र पंचशिखाचार्यस्य शिष्यपरम्परा क्रमेण तत्र तस्य पंचशिखस्य शिष्यः कः आसीत्, ततः कतिभ्यः पुरुषेभ्यः परं सांख्यकारिका सांख्यतत्त्वम् ईश्वरकृष्णेन अधिगतम् इत्यादि सम्प्रति ज्ञातुं न शक्यते। केचन किञ्चित् उक्तवन्तः, तस्य पूर्वम् अस्माभिः आलोचनं कृतमासीत्। किन्तु यत् ज्ञानं परमर्षिणा कपिलेन प्रदत्तम् आसुरये, आसुरिश्च पंचशिखाय, स च षष्टितन्त्रात्मकः ग्रन्थः, षष्टितन्त्रात्मकं ग्रन्थं रचितवान्। तस्यैव शिष्यपरम्पराक्रमेण ईश्वरकृष्णः इदं ज्ञानं प्राप्य अस्माकं बोधार्थम् आर्याच्छन्दसा सप्तति प्रायाभिः कारिकाभिः, संपूर्णतया सप्ततिः कारिका इति नास्ति, सप्ततितः किञ्चित् पूर्वमेव इति अस्माभिः दृष्टम्। अष्टषष्टितमकारिकायामेव ग्रन्थस्य उपसंहारस्तु सञ्जातः। इदानीं तु केवलं ग्रन्थस्य परिचयादिकं दीयते। अत्यन्तं संक्षेपेण यत् षष्टितन्त्रमेव आसीत्, षष्टिग्रन्थाः अथवा षष्टि अध्यायाः एव आसन्, तदत्यन्तं संक्षिप्तरूपेण सिद्धान्तस्य षष्टितन्त्रग्रन्थस्य सिद्धान्तः सांख्यकारिका इत्याख्ये ग्रन्थे निबद्धः वर्तते। अतः अस्य सुवर्णसप्ततिः इत्यपि नाम, यतः केवलं सप्तत्या कारिकाभिः एतावान् विषयः अनेन महोदयेन प्रतिपादितः, एतत् विशिष्टम्। अतः सुवर्णसप्ततिः इति यन्नाम अस्ति, तन्नाम इदानीमेव अस्माभिरुक्तं खलु, परमार्थः इति कश्चित् ऋषिः एव, ऋषिः इति वक्तव्यम् अथवा कश्चित् विद्वान्, सः चैनिकभाषायाम् अस्य ग्रन्थस्य अनुवादं कृतवान्। स एव तस्य अनुवादे सुवर्णसप्ततिः इति नाम दत्तवान् आसीत्। अत्र सप्तत्यां कारिकासु ये अर्थाः ते कृत्स्नस्य षष्टितन्त्रस्य, षष्टितन्त्रे ये सिद्धान्ताः आसन्, सर्वे सिद्धान्ताः अत्र प्रतिपादिताः। केवलम् अत्र आख्यायिकाः परवादाश्च न सन्ति, आख्यायिका विरहिताः। इत्युक्ते षष्टितन्त्रग्रन्थः आख्यायिकाभिः प्रकीर्णः आसीत् इति उच्यते। इत्युक्ते विविधकथादिकम् उक्त्वा सः सिद्धान्तं प्रतिपादयति स्म षष्टितन्त्रग्रन्थे। अपि च परमतखण्डनमपि बहुत्र आसीत्। तमंशं
अपहाय आख्यायिकांशः तत्र त्यक्तः, अन्यमत परमत खंडनांशश्च त्यक्तः, सिद्धांत मात्रम अत्र ग्रंथे सांख्यकारिकाख्ये ग्रंथे ईश्वर कृष्णेन भगवता प्रतिपादितः। एवंच प्रायः मासं यावत् अस्माभिः सांख्यकारिका ग्रंथस्य अध्ययनाय प्रयासः कृतः। यावत् मया ज्ञातं तावत् भवतां पुरस्ताद् उपस्थापितं। कुत्रचित् किमपि यदि त्रुटितं स्यात् तत्र भवन्तः सूचयन्ति चेत् अहं तत्र परिष्कारमपि करिष्यामि। भवतामपि अनेन उपकारः जातः स्यात् इति मन्ये। यदि भवताम् उपकारः अस्ति तदा एव अस्य सम्पूर्णस्य मासात्मक प्रवचनस्य सार्थक्यम्, अन्यथा तु व्यर्थमेव भविष्यति इति। एतावता सांख्यकारिका ग्रन्थस्य प्रवचनं सम्पन्नमस्ति। भवतां कुत्रापि कोऽपि प्रश्नः अस्ति चेत् पृच्छन्तु। श्वः समाने एव काले समापनसत्रमस्ति। तत्र उपतिष्ठन्तु सर्वे इति। यद्यपि श्वः विषयस्य पाठनं तु नास्ति, अथापि श्वस्तनकार्यक्रमः महत्त्वपूर्णः वर्तते। केचन विचाराः श्वः अपि भविष्यन्ति। अपि च भवतां सर्वेषां कृते एकं फीडबैक फॉर्म दास्यते। तत्र तत् फीडबैक फॉर्म भवन्तः प्रपूर्य प्रयच्छन्तु, प्रत्यर्पयन्तु। तदनुसारेण भवतां प्रमाणपत्रादिकमपि दीयते। अतः इदानीं यदि भवतां प्रश्नादिकमस्ति तर्हि पृच्छन्तु, अन्यथा समापयामः। अस्तु। ओम शांति शांति शांति। हरि ओम तत्सत्। श्री राम कृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।